श्रीसूक्तम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्मयं विन्देयं गामस्यं पुरुषानहम् अश्वपूर्वां रथमज्जां हस्तिनादप्रबोधिनीं श्रियं देहीमुपह्यये श्रीर्मादेवी जुषतां कांस्मोऽस्मितां हिरण्यप्राकारां मार्धां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मास्तां पद्मवर्णां ह्योपह्यये श्रियं चन्द्रां मभ्रासां निशां ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं सरणिमहं प्रपद्ये लक्ष्मीर्मे नश्यतां वृणे आदित्यवर्णे तमसोदिजाते वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुजन्तु मायान्तरायाच्च बाह्य अलक्ष्मी उपैतुमान् देव सखा कीर्तिमा मणिना सह कः परादद्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे कुक्षिपासामलां ज्येष्ठां लक्ष्मीं नाशय मह्यम् अभूतिमसमुद्धिं च सर्वाणि मे गुहात् गन्धद्वारां दुरादष्टां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिपाह्ययो श्रियं स्मीर्मे भजतु अलक्ष्मीर्नश्यते मनसः काममाकूतिं वाचस्य मसीमहे पशूनां रूपमन्यस्य मयि श्रीश्रेतां यशः कर्धमेन प्रजाभूता मयि सम्भवकर्धमा श्रियं वासय मे कुले मातरां पद्ममालिनीम् अपस्तृजन्तु स्निग्धादिचिक्लीतवसमे गृहे निचं देहि मातरं श्रियं वासय मे कुले आर्धां मुष्करिणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्धां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम् आवह जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्मयीं प्रभूतं गासोदास्योऽस्यां विन्देयं पुरुषानहं यस्सुचिः प्रयतो भूत्वा जोह्यदां दाज्यमह्ययं श्रियं पञ्चदशच्छं च श्रीकामः सततं जपेत् आनन्दकर्धमच्चेतचिक्लीत इति विश्रुताः ऋषस्तयोत्रयपुत्राः स्वय श्रीदेवी देवता पद्मासने पद्मउरु पद्माक्षी पद्मसंभवे त्वं मां भजस्य पद्माक्षी येन यसौख्या लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तस्याजो विगोरदम् प्रजानां भवति माता आयुष्मन्तु करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्नि धनं वायु धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्रुते वैनतेय सोमं पिब सोमं पिबमृताः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपे सदा वर्षन्तु ते विभावरिदिवो अभ्रसः विद्रुतः रोहन्तु सर्वबीजान्यव ब्रह्मदिशो जहि पद्मप्रिये पद्मिनी पद्महस्ते पद्मालये पद्मदलयताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधृत्रः या सा पद्मासनस्था विपुलकटितटी पद्मपत्रयताक्षी गम्भीरा वर्तनाभिस्तनभरनमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यगन्धर्मणिगणखचितं स्नापिता हेमकुम्भे नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटिम्बिनीं सर्वसिद्धां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी क्षमा प्रसन्ना मम सर्वदा वराङ्कुशे पाशमभीतिमुद्रां कर्तेरहन्तीं कमलासनस्तां बालात्ककोटिप्रतिभां त्रिनेत्रां भजे माम् अम्बा जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते।